जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमूरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ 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 जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमूरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमूरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमूरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमूरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ
जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं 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 तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं
जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ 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 कुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ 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 जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ
जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं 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 तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ
जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ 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 जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ
जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं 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 तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ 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 जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ
ॐ जपाकुसुमसङ्काशं काश्यपेयं महाद्रुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् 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 कुसुमसङ्काशं काश्यपेयं महाद्रुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाद्रुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् जपाकुसुमसङ्काशं काश्यपेयं महाद्रुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ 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 जपाकुसुमसङ्काशं काश्यपेयं महाद्रुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ
ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् ॐ जपाकुसुमसङ्काशं काश्यपेयं महाधृतिं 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 तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्।